ओम हातमा चन्दन अक्षता फूल लिनु आफ्नो इष्ट देवताहरूलाई सम्झेर ध्यान गर्नु। ओम स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु दीपदस्वां मरुतः वृष्णिमातरः शुभं जावानो विदते भुजन्मयः अग्निजुवा मानवः सूरचक्षसो विश्वेनो देवा अवसादमन्विः भद्रं कर्णेभिः शृणुयाम देवा भद्रं वसेमाचभिर्यजत्राः स्थिरैर्यङ्ग्रे दुष्टवागुंसस्तनो दीर्घश्रीमहि देवहितं जलायुः सदवेदु शरदो देवाय त्राणसग्राजरसन्तनो नामः बुधासो यत्र वितरो भवन्तिमान् मर्यादेरिततायुवन्तो अदितिजोरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विषेदेवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् यो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेव। ओम सर्वेश्वर देवताभ्यो नमः पांचदेवी देवताभ्यो नमो नमः कुल देवताभ्यो नमः स्थान देवताभ्यो नमः ग्राम देवताभ्यो नमः वास्तु देवताभ्यो नमः। ओम हातमा चन्दन अक्षता फूल लिनु आफ्नो इष्ट देवताहरूलाई सम्झेर ध्यान गर्नु। ओम स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु दीपदस्वां मरुतः वृष्णिमातरः शुभं जावानो विदते भुजन्मयः अग्निजुवा मानवः सूरचक्षसो विश्वेनो देवा अवसादमन्विः भद्रं कर्णेभिः शृणुयाम देवा भद्रं वसेमाचभिर्यजत्राः स्थिरैर्यङ्ग्रे दुष्टवागुंसस्तनो दीर्घश्रीमहि देवहितं जलायुः सदवेदु शरदो देवाय त्राणसग्राजरसन्तनो नामः बुधासो यत्र वितरो भवन्तिमान् मर्यादेरिततायुवन्तो अदितिजोरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विषेदेवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् यो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेव। ओम सर्वेश्वर देवताभ्यो नमः पांचदेवी देवताभ्यो नमो नमः कुल देवताभ्यो नमः स्थान देवताभ्यो नमः ग्राम देवताभ्यो नमः वास्तु देवताभ्यो नमः। ओम हातमा चन्दन अक्षता फूल लिनु आफ्नो इष्ट देवताहरूलाई सम्झेर ध्यान गर्नु। ओम स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु दीपदस्वां मरुतः वृष्णिमातरः शुभं जावानो विदते भुजन्मयः अग्निजुवा मानवः सूरचक्षसो विश्वेनो देवा अवसादमन्विः भद्रं कर्णेभिः शृणुयाम देवा भद्रं वसेमाचभिर्यजत्राः स्थिरैर्यङ्ग्रे दुष्टवागुंसस्तनो दीर्घश्रीमहि देवहितं जलायुः
सतबिंदु शरणो हन्ति देवाय त्राणसराजर सन्तनो नामः बुधासो यत्र वितरो भवन्ति मानो मर्यादेरिषतायुवन्तो अदितिजोरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विषे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् यो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनपदयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेव। ओम सर्वेश्वर देवताभ्यो नमः पांचदेवी देवताभ्यो नमो नमः कुल देवताभ्यो नमः स्थान देवताभ्यो नमः ग्राम देवताभ्यो नमः वास्तु देवताभ्यो नमः।